घटे उदित पंचदेवता यथा संभव अमृत भोजन हिरण्यगर्भ संवर्तग्रे भूतस्वादपुरे स्वाहा प्राणाय स्वाहा स्वाहा व्यानाय स्वाहा उदनाय स्वाहा समनाय स्वाहा लंबोदराय व्याधिपंचभूताभ्यो नैवेद्यं स्वाहा देवानमपि देवाय देवानं दैवताय च चम्य कल्पयामास सुधेनां सुधेतवे। ओं पंचामृतमया नीतं पयोदधिकृतं मधु शर्कराज समायुक्तं स्नानार्थं प्रतिगृह्यतं। ओं विश्वकर्माय पंचामृतेन स्नापयामि स्नापय। शुद्ध्योदकेन संयुक्ते चन्दनेन सुवासिते स्नानं कृत्वा धुले तथा शान्ति कुरुष्व मे काव्यपदारिणी तुङ्गभद्रा सरस्वती गङ्गा च जमुना संवाह स्नानार्थं प्रतिगृह्यतं। सहस्रश्रेष्ठ चन्दनं प्रतिगृह्यतं। गृहाणां जगदीश्वर नानावर्णासु पुष्पाणि पद्म कैमन्दार परिजातानि पुष्पाणि विनियोजयते। पुष्पेतर वसत लक्ष्मी लक्ष्मीर्वसते पुष्पने लक्ष्मी सा वसत स्वामी सोमनदास्तमे हिरण्यगर्भ संभवर्तग्रे भूतस्य धातपतिरेकवासिते सदाधर पृथिवीद्यामो ते मम तस्मै देवाय अभिषा विधेमा विश्वकर्मा महाभूता मुदगर धारणं ग्रहणं कृपया पूजा करोते। शुभदेव विश्वकर्माय ध्यान पुष्पां समर्पयामि। कुशत्रयं गोमयस्य वज्र पुनः कुशत्र उदकपत्रम् उदकपत्रम उदकपत्रम गोम गोमयो दकेन उपलिप्य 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 वज्रेण वा वज्रार्थम् उल्लिख्य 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 ब्राह्मणे स अनामिकाङ्गुष्ठाभम् उद्धृत उद्धृतः उद्धृतः अग्नि पञ्चभू संस्करणाग्नि तापयामि हवामहे। ଲକ୍ଷ୍ମୀଧର ଟିକେ ଗାଡ଼ି ପୂଜା ହେଇଥାନ୍ତା ନା ମୁଁ ମାନେ। ॐ नज्यजवतिसंयुक्तं प्रत्यङ्गना तिष्ठते सर्वतोरमुख। ॐ अग्निपञ्चाक्षरमन्त्रस्य पुस्तविरूपज्ञ ऋषिगुरु श्री छन्द अग्निदेवता हं बीजं हं शक्ति दधे जगत्र घृत कल्होळ प्रवरः होम कर्मणि अग्नि अर्चने रेविनि जग धाराय नमः, दीपधाराय नमः। ॐ बोधिपदपरूपस्वं कर्म साक्षी विघ्नकृतो जपत्म कर्म समाप्ति स्यादवतं स्वस्तिर्भवः। तद्य च वर्धे संयुक्तं बह्निना विदितं मया दीपं गृहाणं रवेश त्रैलोक्य तिमिराप बोधिपदवरूपस्वं कर्म साक्षी विघ्नकृतो जपत्म कर्म समाप्ति स्यादवतं स्वस्तिरो भवः। वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। ଗୋଟେ ଦୀପ ଆଣିଥିଲି। ॐ ब्रह्मणे स्वाहा, इदं ब्रह्मणे। ॐ प्रजापतये स्वाहा, इदं प्रजापतये पूर्वाधारः। ॐ समाय स्वाहा, इदं समाय दक्षिणाधारः। ॐ गुहाय स्वाहा, इदं गुहाय पश्चिमाधारः। ॐ इन्द्राय स्वाहा, इदं इन्द्राय उत्तराधारः। ॐ भू स्वाहा, इदं भू। ॐ भुवः स्वाहा, इदं भुवः। ॐ स्वः स्वाहा, इदं स्वः। ॐ भूर्भुवः स्वाहा, इदं भूर्भुवः स्व। ॐ गणनाथ गणपते वामहे, प्रियनाथ प्रियपते वामहे, निधिनाथ निधिपते वामहे। वसो मम भूर्भुवः स्वः स्वाहा, इदं गणपतये। ॐ अपापति वं वरुणाय स्वाहा, इदं वरुणाय। ॐ आकृष्टेन रजसा वर्तमान निवेशैन मृतं च हिरण्येन सवितारधना भुजाति भुवनानि पश्यन स्वाहा। इदं अदित्यादीनवग्रहेभ्यो अमन्द्रातारमिन्द्रमवितारमिन्द्र हवै हवै स्वपुत्रमिन्द्र ह्यामि चक्र पुरुषमिन्द्र च स्तुतिर्मघबाधतीन्द्र स्वाहा। जमिन्द्रादि दश दिगपालेभ्यो तं जदग्रामे जदरणी जसभया जदिन्द्रिय जदनसकमाभया विन्दतो योजमये स्वाहा। इदं ग्रामो देवता वै। ॐ विश्वकर्मा महाभूतालुभधारणं ग्रहणं कृपया पूजा भुरोदे शुभदे भव स्वाहा। इदं विश्वकर्मणे विष्णुनमित्यादिवं प्रबोधत विधिविशेषण। ହାତ ଯୋଡ଼ି ବସ। ମୁଁ ଯେତେବେଳେ ଘିଅ ପକେଇ ଲାଇନରେ ଯୋଉ ରହିଲା ଭଲ ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣମ ଗୃହାଣಂ କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣಂ ଗୃହାଣಂ କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣಂ ଗୃହାଣं କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣं ଗୃହାଣं କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣं ଗୃହାଣं କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରଣं ଗୃହାଣं କୃପୟା ପୂଜା ବରୋଦେ ଶୁଭଦେ ଭବ ସ୍ୱାହା। ଇଦं ବିଶ୍ୱକର୍ମାୟ। ଅଂ ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୋହ ମୁଦଗର ଧାରୟ ଚନ୍ଦନେଶ୍ୱରାୟ ସ୍ୱାହା। ଚନ୍ଦନେଶ୍ୱରାୟ ଗୋକର୍ଣ୍ଣେଶ୍ୱରାୟ ସ୍ୱାହା। ଗୋକର୍ଣ୍ଣେଶ୍ୱରାୟ ଈଶାନେଶ୍ୱରାୟ ସ୍ୱାହା। ଈଶାନେଶ୍ୱରାୟ ଲୋକନାଥେଶ୍ୱରାୟ ସ୍ୱାହା। ଲୋକନାଥେଶ୍ୱରାୟ ରାମେଶ୍ୱରାୟ ସ୍ୱାହା। ରାମେଶ୍ୱରାୟ ଆଖଣ୍ଡଳେଶ୍ୱରାୟ ସ୍ୱାହା। ଆଖଣ୍ଡଳେଶ୍ୱରାୟ ପ୍ରଥମେ ଚ ମହାଦେବ, ଦ୍ୱିତୀୟ ଚ ମହେଶ୍ୱର, ତୃତୀୟ ଶଙ୍କର ନାମ, ଚତୁର୍ଥ ବୃଷଭ ଧ୍ୱଜ, ପଞ୍ଚମୀ ସୂର୍ଯ୍ୟ ଭାସ୍କର, ଷଷ୍ଠୀ କାମାଙ୍ଗନାସନ, ସପ୍ତମୀ ଦେବଦେବସ୍ୟ ନୀଳକଣ୍ଠମଧାଷ୍ଟମ, ନବମୀ ଈଶ୍ୱର ନାମ, ଦଶମୀ ପାର୍ବତୀ ପ୍ରିୟ, ରୁଦ୍ର ଏକାଦଶ ନାମ, ଦ୍ୱାଦଶ ଶିବମୁଚ୍ୟତେ ସ୍ୱାହା। ଦ୍ୱାଦଶ ଜ୍ୟୋତିର୍ଲିଙ୍ଗାୟ ଓಂ ଅମ୍ବେ କୁମ୍ବାଲିକି ନମାନୈତି କର୍ଷନମ ସସ୍ୱସ୍ତ ହସଭଦ୍ରିକା କମ୍ପିଲବାସିନୀ ସ୍ୱାହା। ଗ୍ରାମ ଦେବତା ବୈ ଓಂ ମା ମଲ୍ୟାବଳି ଦେବେ ସ୍ୱାହା। ମଲ୍ୟାବଳି ଦେବେ ମା ତାରିଣୀ ଦେବେ ସ୍ୱାହା। ତାରିଣୀ ଦେବେ ମା ହିଙ୍ଗୁଳାୟ ସ୍ୱାହା। ହିଙ୍ଗୁଳାୟ ମା ମଙ୍ଗଳାୟ ସ୍ୱାହା। ମଙ୍ଗଳାୟ ଓಂ ମା ବିରଜାୟ ସ୍ୱାହା। ବିରଜାୟ ଓಂ ମା ଦୁର୍ଗା ଦେବୀ ସ୍ୱାହା। ଦୁର୍ଗା ଦେବୀ ମା ଚର୍ଚ୍ଚିକାୟ ସ୍ୱାହା। ଚର୍ଚ୍ଚିକାୟ ମା ସମଲାୟ ସ୍ୱାହା। ସମଲାୟ ଓಂ ରାମ ରାମାୟ ସ୍ୱାହା। ରାମଚନ୍ଦ୍ର ସପରିବାରାୟ ଓಂ ହନୁମତୋ ସ୍ୱାହା। ହନୁମତୋ ରାଧାକୃଷ୍ଣାୟ ସ୍ୱାହା। ରାଧାକୃଷ୍ଣାୟ ଲକ୍ଷ୍ମୀନାରାୟଣାୟ ସ୍ୱାହା। ଲକ୍ଷ୍ମୀନାରାୟଣାୟ ଓಂ ସର୍ବେଭ୍ୟୋ ଦେବାଦେବୀଭ୍ୟୋ ସ୍ୱାହା। ଇଦଂ ସର୍ବେଭ୍ୟୋ ଦେବାଦେବୀଭ୍ୟୋ ପୂର୍ଣ୍ଣାଦେବୀ ପରାପଦ ସମ୍ପନ୍ନା ପୁନରାପଦ ପଶ୍ଚିମ ବିଘ୍ନ ମହିଷମୃଦଂ ସ୍ତୁତଗ୍ରतो ପୂର୍ଣ୍ଣେ ସ୍ୱାହା। ପୂର୍ଣ୍ଣେ ସର୍ବେଭ୍ୟୋ ଦେବାଦେବୀଭ୍ୟୋ ଭୂମି ସନ୍ତୁଷ୍ଟ ଭବ, अस्माकं वरदो भव, यजमानस्य वरदो भव, यस्यार्थे क्रियते होम तस्य सन्ते प्रयच्छ मे। ପକେଇ ଦିଅ ଓ ଯୋଗ୍ୟ। ସମୁଦ୍ର ଗଛ ସ୍ୱାହା, ରାତ୍ର ଗଛ ସ୍ୱାହା, ଗଛ ଗଛ ପୃଥିବୀ ଭସ୍ମନାପଣ ସ୍ୱାହା ପ୍ରାଣାୟ ସ୍ୱାହା, ଅପାନାୟ ସ୍ୱାହା, ବ୍ୟାନାୟ ସ୍ୱାହା, ଉଦାନାୟ ସ୍ୱାହା, ସମାନାୟ ସ୍ୱାହା। ବିଶ୍ୱକର୍ମା ମହାଭୂତାଲୁ ହୋମୁଦଗର ଧାରଣಂ ଗ୍ରହଣଂ କୃପୟା ପୂଜା ପରଦେ ଶୁଭଦେବ ବିଶ୍ୱକର୍ମାୟ ସ୍ୱମୀରମ ସ୍ୱାହା। ଦେବାନାଂ ଦେବାୟ ଦେବାନାଂ ଦୈବତାୟ ଚ ହଙ୍ଗାଚମ୍ୟ କଳ୍ପୟାମାସମ ସୁଧିनं ସୁଧିହେତୟୁ। ଓಂ ଖ୍ରौं ପାତାଳ ନୃସିଂହାୟ ହୁଁ ଫଟ ସ୍ୱାହା। ଓಂ ଖ୍ରौं ପାତାଳ ନୃସିଂହାୟ ହୁଁ ଫଟ ସ୍ୱାହା। ଓಂ ଖ୍ରौं ପାତାଳ ନୃସିଂହାୟ ହୁଁ ଫଟ ସ୍ୱାହା। ଖ୍ରौं ପାତାଳ ନୃସିଂହାୟ ହୁଁ ଫଟ ସ୍ୱାହା। ଖ୍ରौं ପାତାଳ ନୃସିଂହାୟ ହୁଁ ଫଟ ସ୍ୱାହା। ଆମେ ଜାଣି ଦୋକାନ ଚାରିପାଖ ଖବର ଦେ। ଆଜ୍ଞା। ସେପଟେ ଠିଆ ଘାଟ ଗୁଜୁରା ଖବର ଦିଅ, ଏପଟେ ଠିଆ ହିରଣ୍ୟଗର୍ଭସମବର୍ତ୍ତଦଗ୍ରେ ଭୂତସଜାତପତିରେକବାସିତ ସଦାଧର ପୃଥିବୀ ଦ୍ୟାମୁତେ ମମ କସ୍ମୈ ଦେବାୟ ହବିଷା ବିଧେମ। କର୍ପୂର ଗୌରಂ କରୁଣାବତାରಂ ସଂସାରସାରं ଭୁଜଗେନ୍ଦ୍ରହାରं ସଦା ବସନ୍तं ହୃଦୟାରବିନ୍ଦେ ଭୁବନ ଭୁବନୀ ସहितं ନମାମି। ତୀର୍ଥାୟ ଯଜମାନେ ତୀର୍ଥାୟ ପୁନରାଗମନେ ଗଚ୍ଛ, ସୁସ୍ଥନ ଗଚ୍ଛ, ସ୍ୱସ୍ତି ସ୍ୱସ୍ତି ସ୍ୱସ୍ତି। ପାଣି ଦେଲେ ତତେ ପିଇବା ନା କି? ଆଉ କ'ଣ କହୁଛୁ ତ? ତମ ଠାକୁର ଭୋଗ ଖାଇସାରିଲାଣି ନା? ହଁ, ସୁନା ତ ଆଉ ଲାଇନ୍ଟା ଗଲା, କ'ଣ କରିବା? ତଳେ କୋଉଠି ଇଏ କରିଦେବୁ।